श्रीगणेशाय न महावक्रतोण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा या कुन्देन्दुतुषारहार्धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकराया श्वेतपद्मासना या ब्रह्माच्युत शङ्करप्रभूतिभिर्दैव सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनम् समुद्रवसने देवि पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं शमस्व मे सर्वेपि सुखिनः सन्तु सर्वे सन्तु निरामयः सर्वे, सर्वे भद्राणि पश्यन्तु मः कश्चिद्दुःभाग्भवे या देवि सर्वभूतेषु मातृरूपेण संस्थितः या देवि सर्वभूतेषु शक्तिरूपेण संस्थितः या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्य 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 नमो नमः सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दौ कृष्णं वन्दे जगद्गुरुम् राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव ॐ मा सद्गमय मा ज्योतिर्गमय मृत्युर्मा अमृतं गमय ॐ शान्तिः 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 गणेशाय नमः श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरा राधारोमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरा दामोदर महोदार निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरा गरुड भज वैकुण्ठ निवासिन् कैश वाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरा शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मा भवसागरा त्वयि माता त्वयि पिता बन्धु सद्गुरुस्त्वं दयानिधे त्वत्त्वन्यो न परो देवस्त्राहि मां भवसागरा न जानि दानधर्मादि योगं यागं दपो जपं त्वयिके केवलं कुरु दया त्राहि मां भवसागरा न मत्सुखो यद्यपि पापकर्ता न तव स्वमोथापि हि पापहर्ता विज्ञापितं त्वेतदशेषु साक्षी मामुद्धरार्थं पतितं तवाग्रे श्रीगणेशाय नमः यदीयमाश्रितं पदं समस्तपापनाशकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तविघ्ननाशकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तदुःखनाशनं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदि माश्रितं पदं समस्तपुण्यदायकं पुण्यदायकम् स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तसौख्यदायकं सौख्यदायकम् सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदम् समस्तभाग्यदायकम् सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तशास्त्रबोध धनं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तकर्म सिद्धिदं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तदेवतोषिदं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशे यदीयमाश्रितं पदं समस्तसद्विमुक्तिदं सद्विमुक्तिदं स विष्णुरात्मसत्पदे सुभक् भक्तिमाशु मे दिशे यति सत्यात्मदभाग अभवद विष्णुपादभा तदु्क्पभाग्यस्त स भवद भाग